हरिः ओम् नमस्ते गणपतये तमेवं प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवक्तं माम अवक्तारम् अवसोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्याम् औपश्चात्तात औपुरस्तात्तात अवचोत्तरात्तात अवदक्षिणात्तात अवचोद्ध्वात्तात अवाधरात्तात सर्वतो मां पाहि पाहि समन्तात त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं कालत्रयातीतः त्वं देहत्रयातीतः त्वं मूलाधारस्थोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरोम गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपम् गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्तरूपम् बिन्दुरुत्तररूपम् नादः सन्धानम् संहिता सन्धिः शैषा गणेशविद्या गणकऋषिः निश्चितगायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गं गणपते नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् अभयं वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितम् भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायन्ति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः एतत् अथर्वशीरो यो धीते स ब्रह्मभूयाय कल्पते स सर्वविघ्नैर्बाध्यते स सर्वतः सुखमेधते स पञ्चमहापातकोत्पातकात् प्रमुच्यते सायं मधीयानो दिवस्कृतं पापं नाशयति प्रातर्धीयानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो अपापो भवति धर्मार्थकाममोक्षं च विन्दति इदम् अथर्वशीर्षं वशिष्याय न देयम् यो यदि मोहादाशयति स पापीयान् भवति सहर्षा वर्तनाद्यं यं कामम् अधीते तं तमनेन साधयेत् अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्या मनस्पते स विद्यावान् भवति इत्यथर्ववाक्यम् ब्रह्माद्याचरणं विद्यात् न बिभेति कदाचनेति
यो दूर्वाङ्कुरैर्यजति स वैष्णवोपमो भवति। यो लाजैर्यजति स यशोवान् भवति, स मेधावान् भवति। यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति। यः साज्यसमृद्धिर्यजति स सर्वं लभते, स सर्वं लभते। अष्टौ ब्राह्मणान् सम्यक् ग्राहित्वा सूर्यवर्चस्वी भवति। सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा जपत्वा सिद्धमन्त्रो भवति। महाविघ्नात् प्रमुच्यते, महापापात् प्रमुच्यते, महादोषात् प्रमुच्यते। स सर्वविद् भवति, स सर्वविद् भवति। य एवं वेद। ॐ भद्रं कर्णेभिः शृणुयाम देवा, भद्रं पश्येम सविर्जयत्राः। स्थिरैरङ्गे तुष्टुवागुं स्वस्तनोर्वशेमहि देवहितं जदायुः। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधना। गौरी विनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गङ्गाधरः शिरः पातु भालम् अर्धेन्दुशेखरः। नयने मदनध्वंसे कर्णो सर्पविभूषण। घ्राणं पातु पुरारात्रिः मुखं पातु जगत्पतिः। जिह्वां वागीश्वरः पातु कन्धरां सितिकन्धरः। श्रीकण्ठः पातु मे कण्ठं स्कन्दो विश्वधुरन्धरः। भुजो भूभारसंहर्ता करौ पातु पिनाकधिक्। हृदयं शङ्करः पातु जठरं गिरिजापतिः। नाभिं मृत्युञ्जयः पातु कटी व्याघ्राञ्जिनाम्बरः। शक्तिनी पातु दीनार्त शरणागतवत्सलः। ऊरो महेश्वरः पातु जानुनी जगदीश्वरः। जङ्घे पातु जगत्कर्ता गुल्फो पातु गणाधिपः। चरणौ करुणा सिन्धु सर्वाङ्गानि सदाशिवः। एतां शिवबलोपेतां रक्ष्यां यः सुकृते पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमवाप्नुयात्। ग्रहभूतपिशाचाद्या त्रैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात्। अभयं करनामेदं कवचं पार्वतीपतेः। भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत्। प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत्। रत्नः कल्पितमासनं हिमजलः स्नानं च दिव्याम्बरं। नानारत्नविभूषितं मृगमदा मोदाङ्कितं चन्दनं। जाते चम्पकबिल्वपत्ररचितं पुष्पं च धूपं तथा। दीपं देवदयानिधे पशुपते रत्कल्पितं गृह्यताम्। सौवर्णेन नवरत्नखण्डरचिते पात्रे घृतं पायसं। भक्ष्यं पञ्चविधं पयोदधियुतं रम्भाफलं पानकम्। शाकानामयुतं जलं रुचिकरं कर्पूरखण्डोज्ज्वलं। ताम्बूलं मनसा मया विरचितं भक्त्या प्रभो स्वीकुरु। छत्रं चामरयोर्युगं व्यजनकं
चादर्शकं निर्मलं वीणाभेरिमृदङ्गकाहलकला गीतं च नित्यं तथा साष्टाङ्गं प्रणतिः स्तुतिर्बहुविधा एतत्समस्तं मया सङ्कल्पेन समर्पितं तव विभो पूजाग्रहाण प्रभो आत्मा त्वं गिरिजामतिः सहचरः प्राणः शरीरं गृहं पूजा ते विषयोपभोगरचना निद्रा समाधिस्थितिः सञ्चारः पदयोः प्रदक्षिणविधि स्तोत्राणि सर्वा गिरो यद्यत् कर्म करोमि तत्तदखिलं शम्भो तवाराधनम् करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वा पराधं विहितमविहितं वा सर्वमेतच्छमस्व जय जय करुणाब्धे श्रीमहादेव शम्भो। हरिः ओम् नमस्ते गणपतये तमेवं प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवक्तं माम अवक्तारम् अवसोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् औपश्चात्तात औपुरस्तात्तात अवचोत्तरात्तात अवदक्षिणात्तात अवचोद्ध्वात्तात अवाधरात्तात सर्वतो मां पाहि पाहि समन्तात त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं कालत्रयातीतः त्वं देहत्रयातीतः त्वं मूलाधारस्थोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरोम गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपम् गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्तरूपम् बिन्दुरुत्तररूपम् नादः सन्धानम् संहिता सन्धिः शैषा गणेशविद्या गणकऋषिः निश्चित गायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गं गणपते नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् अभयं वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायन्ति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदराय एकदन्ताय
विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। एतत् अथर्वशीरो यो धीते स ब्रह्मभूयाय कल्पते स सर्वविघ्नैर्बाध्यते स सर्वतः सुखमेधते स पञ्चमहापातकोत्पातकात् प्रमुच्यते सायं मधीयानो दिवस्कृतं पापं नाशयति प्रातर्धीयानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो अपापो भवति धर्मार्थकाममोक्षं च विन्दति इदम् अथर्वशीर्षं शिष्याय न देयम् यो यदि मोहादाशयति स पापीयान् भवति सहर्षा वर्तनाद्यं यं कामम् अधीते तं तमनेन साधयेत् अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्या मनस्पते स विद्यावान् भवति इत्यथर्ववाक्यम् ब्रह्माद्याचरणं विद्यात् न बिभेति कदाचनेति यो दूर्वाङ्कुरैर्यजति स वैष्णवोपमो भवति यो लाजैर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साज्यसमृद्धिर्यजति स सर्वं लभते स सर्वं लभते अष्टौ ब्राह्मणान् सम्यक् ग्राहीत्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा जपत्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महापापात् प्रमुच्यते महादोषात् प्रमुच्यते स सर्वविद् भवति स सर्वविद् भवति य एवं वेद। ॐ भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येम सविर्जयत्राः स्थिरैरङ्गे तुष्टुवागुं सस्तनोभिर्वशेमहि देवहितं जदायुः। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधन गौरी विनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गङ्गाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसे कर्णो सर्पविभूषण घ्राणं पातु पुरारात्रिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरां सितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्दो विश्वधुरन्धरः भुजो भूभारसंहर्ता करौ पातु पिनाकधिक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटी व्याघ्राञ्जिनाम्बरः शक्तिनी पातु दीनार्त शरणागतवत्सलः ऊरो महेश्वरः पातु जानुनी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फो पातु गणाधिपः चरणौ करुणा सिन्धु सर्वाङ्गानि सदाशिवः एतां शिवबलोपेतां रक्ष्यां यः सुकृते पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमवाप्नुयात् ग्रहभूतपिशाचाद्या त्रैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात् अभयं करनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत्।
रत्नः कल्पितमासनं हिमजलः स्नानं च दिव्याम्बरम् नानारत्नविभूषितं मृगमदा मोदाङ्कितं चन्दनम् जाते चम्पकबिल्वपत्ररचितं पुष्पं च धूपं तथा दीपं देवदयानिधे पशुपते रत्कल्पितं गृह्यताम् सौवर्णे नवरत्नखण्डरचिते पात्रे घृतं पायसं भक्ष्यं पञ्चविधं पयोदधियुतं रम्भाफलं पानकं शाकानामयुतं जलं रुचिकरं कर्पूरखण्डोज्ज्वलं ताम्बूलं मनसा मया विरचितं भक्त्या प्रभो स्वीकुरु छत्रं चामरयोर्युगं व्यजनकं चादर्शकं निर्मलं वीणाभेरिमृदङ्गकाहलकला गीतं च नित्यं तथा साष्टाङ्गं प्रणतिः स्तुतिर्बहुविधा एतत्समस्तं मया सङ्कल्पेन समर्पितं तव विभो पूजाग्रहाण प्रभो आत्मा त्वं गिरिजामतिः सहचरः प्राणः शरीरं गृहं पूजा ते विषयोपभोगरचना निद्रा समाधिस्थितिः सञ्चारः पदयोः प्रदक्षिणविधि स्तोत्राणि सर्वा गिरो यद्यत् कर्म करोमि तत्तदखिलं शम्भो तवाराधनम् करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वा पराधं विहितमविहितं वा सर्वमेतच्छमस्व जय जय करुणाब्धे श्रीमहादेव शम्भो। हरिः ओं नमस्ते गणपतये तमेवं प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवक्तं माम अवक्तारम् अवसोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्याम् औपश्चात्तात औपुरस्तात्तात अवचोत्तरात्तात अवदक्षिणात्तात अवचोद्ध्वात्तात अवाधरात्तात सर्वतो मां पाहि पाहि समन्तात त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं कालत्रयातीतः त्वं देहत्रयातीतः त्वं मूलाधारस्थोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरोम गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपम् गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्तरूपम् बिन्दुरुत्तररूपम् नादः सन्धानम् संहिता सन्धिः शैषा गणेशविद्या
गणक ऋषिः निश्चित गायत्री छन्दः श्रीमहागणपतिर्देवता। ॐ गं गणपते नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् अभयं वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितम् भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायन्ति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। एतत् अथर्वशीरो यो धीते स ब्रह्मभूयाय कल्पते स सर्वविघ्नैर्बाध्यते स सर्वतः सुखमेधते स पञ्चमहापातकोत्पातकात् प्रमुच्यते। सायं मधीयानो दिवस्कृतं पापं नाशयति प्रातर्धीयानो रात्रिकृतं पापं नाशयति। सायं प्रातः प्रयुञ्जानो अपापो भवति धर्मार्थकाममोक्षं च विन्दति। इदम् अथर्वशीर्षं शिष्याय न देयम् यो यदि मोहादाशयति स पापीयान् भवति। सहर्षा वर्तनाद्यं यं कामं मधीते तं तमनेन साधयेत्। अनेन गणपतिमभिषिञ्चति स वाग्मी भवति। चतुर्थ्या मनस्पते स विद्यावान् भवति इत्यथर्ववाक्यं। ब्रह्माद्याचरणं विद्यात् न बिभेति कदाचनेति। यो दूर्वाङ्कुरैर्यजति स वैष्णवोपमो भवति। यो लाजैर्यजति स यशोवान् भवति स मेधावान् भवति। यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति। यः साज्यसमृद्धिर्यजति स सर्वं लभते स सर्वं लभते। अष्टौ ब्राह्मणान् सम्यक् ग्राहीत्वा सूर्यवर्चस्वी भवति। सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा जपत्वा सिद्धमन्त्रो भवति। महाविघ्नात् प्रमुच्यते महापापात् प्रमुच्यते महादोषात् प्रमुच्यते स सर्वविद् भवति स सर्वविद् भवति य एवं वेद। ॐ भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येम सविर्जयत्राः स्थिरैरङ्गे तुष्टुवागुं स्वस्तनोभिर्वशेमहि देवहितं जदायुः। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधना। गौरी विनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गङ्गाधरः शिरः पातु भालम् अर्धेन्दुशेखरः। नयने मदनध्वंसे कर्णो सर्पविभूषण। घ्राणं पातु पुरारात्रिः मुखं पातु जगत्पतिः। जिह्वां वागीश्वरः पातु कन्धरां सितिकन्धरः। श्रीकण्ठः पातु मे कण्ठं स्कन्दो विश्वधुरन्धरः। भुजो भूभारसंहर्ता करौ पातु पिनाकधिक्। हृदयं शङ्करः पातु जठरं गिरिजापतिः। नाभिं मृत्युञ्जयः पातु कटी व्याघ्राञ्जिनाम्बरः। शक्तिनी पातु दीनार्त शरणागतवत्सलः। ऊरो महेश्वरः पातु जानुनी जगदीश्वरः।
जङ्घे पातु जगत्कर्ता गुल्फो पातु गणाधिपः चरणो करुणा सिन्धु सर्वाङ्गानि सदाशिवः एतां शिवबलोपेतां रक्ष्यां यः सुकृते पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमवाप्नुयात् ग्रहभूतपिशाचाद्या त्रैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात् अभयं करनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत्। रत्नः कल्पितमासनं हिमजलः स्नानं च दिव्याम्बरम् नानारत्नविभूषितं मृगमदा मोदाङ्कितं चन्दनम् जाते चम्पकबिल्वपत्ररचितं पुष्पं च धूपं तथा दीपं देवदयानिधे पशुपते रत्कल्पितं गृह्यताम् सौवर्णेन नवरत्नखण्डरचिते पात्रे घृतं पायसं भक्ष्यं पञ्चविधं पयोदधियुतं रम्भाफलं पानकं शाकानामयुतं जलं रुचिकरं कर्पूरखण्डोज्ज्वलं ताम्बूलं मनसा मया विरचितं भक्त्या प्रभो स्वीकुरु छत्रं चामरयोर्युगं व्यजनकं चादर्शकं निर्मलं वीणाभेरिमृदङ्गकाहलकला गीतं च नित्यं तथा साष्टाङ्गं प्रणतिः स्तुतिर्बहुविधा एतत्समस्तं मया सङ्कल्पेन समर्पितं तव विभो पूजाग्रहाण प्रभो आत्मा त्वं गिरिजामतिः सहचरः प्राणः शरीरं गृहं पूजा ते विषयोपभोगरचना निद्रा समाधिस्थितिः सञ्चारः पदयोः प्रदक्षिणविधि स्तोत्राणि सर्वा गिरो यद्यत् कर्म करोमि तत्तदखिलं शम्भो तवाराधनम् करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वा पराधं विहितमविहितं वा सर्वमेतच्छमस्व जय जय करुणाब्धे श्रीमहादेव शम्भो। हरिः ओं नमस्ते गणपतये तमेवं प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवक्तं माम अवक्तारम् अवसोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्याम् औपश्चात्तात औपुरस्तात्तात अवचोत्तरात्तात अवदक्षिणात्तात अवचोद्ध्वात्तात अवाधरात्तात सर्वतो मां पाहि पाहि समन्तात त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति
सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं कालत्रयातीतः त्वं देहत्रयातीतः त्वं मूलाधारस्थोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरोमा गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपम् गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्तरूपम् बिन्दुरुत्तररूपम् नादः सन्धानम् संहिता सन्धिः शैषा गणेशविद्या गणकऋषिः निश्चित गायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गं गणपते नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् अभयं वरदं हस्तैर्बिभ्राणं मूषकध्वजम् रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायन्ति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदरायेकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। एतत् अथर्वशीरो यो धीते स ब्रह्मभूयाय कल्पते स सर्वविघ्नैर्बाध्यते स सर्वतः सुखमेधते स पञ्चमहापातकोत्पातकात् प्रमुच्यते सायं मधीयानो दिवस्कृतं पापं नाशयति प्रातर्धीयानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो अपापो भवति धर्मार्थकाममोक्षं च विन्दति। इदम् अथर्वशीर्षं शिष्याय न देयम् यो यदि मोहादाशयति स पापीयान् भवति सहर्षावर्तनाद्यं यं कामम् अधीते तं तमनेन साधयेत् अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्या मनस्पते स विद्यावान् भवति इत्यथर्ववाक्यम् ब्रह्माद्याचरणं विद्यात् न बिभेति कदाचनेति यो दूर्वाङ्कुरैर्यजति स वैष्णवोपमो भवति यो लाजैर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साज्यसमृद्धिर्यजति स सर्वं लभते स सर्वं लभते। अष्टौ ब्राह्मणान् सम्यक् ग्राहीत्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा जपत्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महापापात् प्रमुच्यते महादोषात् प्रमुच्यते स सर्वविद् भवति स सर्वविद् भवति य एवं वेद। ॐ भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाशविर्जयत्राः स्थिरैरङ्गे तुष्टुवागुं सस्तनोभिर्वशेमहि देवहितं जदायुः। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधन गौरी विनायकोपेतं
पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गङ्गाधरः शिरः पातु भालम् अर्धेन्दुशेखरः, नयने मदनध्वंसे कर्णो सर्पविभूषण। घ्राणं पातु पुरारात्रिः, मुखं पातु जगत्पतिः, जिह्वां वागीश्वरः पातु कन्धरां सितिकन्धरः। श्रीकण्ठः पातु मे कण्ठं, स्कन्दो विश्वधुरन्धरः, भुजो भूभारसंहर्ता करौ पातु पिनाकधिक्। हृदयं शङ्करः पातु जठरं गिरिजापतिः, नाभिं मृत्युञ्जयः पातु कटी व्याघ्राञ्जिनाम्बरः। शक्तिनी पातु दीनार्त शरणागतवत्सलः, ऊरो महेश्वरः पातु जानुनी जगदीश्वरः। जङ्घे पातु जगत्कर्ता, गुल्फो पातु गणाधिपः, चरणौ करुणा सिन्धु सर्वाङ्गानि सदाशिवः। एतां शिवबलोपेतां रक्ष्यां यः सुकृते पठेत्, स भुक्त्वा सकलान् कामान् शिवसायुज्यमवाप्नुयात्। ग्रहभूतपिशाचाद्या त्रैलोक्ये विचरन्ति ये, दूरादासु पलायन्ते शिवनामाभिरक्षणात्। अभयङ्करनामेदं कवचं पार्वतीपतेः, भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत्, प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत्। रत्नः कल्पितमासनं हिमजलः, स्नानं च दिव्याम्बरं, नानारत्नविभूषितं मृगमदा मोदाङ्कितं चन्दनं। जाते चम्पकबिल्वपत्ररचितं, पुष्पं च धूपं तथा दीपं देवदयानिधे पशुपते रत्कल्पितं गृह्यताम्। सौवर्णे नवरत्नखण्डरचिते पात्रे घृतं पायसं, भक्ष्यं पञ्चविधं पयोदधियुतं रम्भाफलं पानकं। शाकानामयुतं जलं रुचिकरं, कर्पूरखण्डोज्ज्वलं, ताम्बूलं मनसा मया विरचितं, भक्त्या प्रभो स्वीकुरु। छत्रं चामरयोर्युगं व्यजनकं, चादर्शकं निर्मलं, वीणाभेरिमृदङ्गकाहलकला, गीतं च नित्यं तथा। साष्टाङ्गं प्रणतिः स्तुतिर्बहुविधा, एतत्समस्तं मया सङ्कल्पेन समर्पितं तव विभो, पूजाग्रहाण प्रभो। आत्मा त्वं गिरिजामतिः सहचरः, प्राणः शरीरं गृहं, पूजा ते विषयोपभोगरचना, निद्रा समाधिस्थितिः। सञ्चारः पदयोः प्रदक्षिणविधि, स्तोत्राणि सर्वा गिरो, यद्यत् कर्म करोमि तत्तदखिलं शम्भो तवाराधनम्। करचरणकृतं वा कायजं कर्मजं वा, श्रवणनयनजं वा मानसं वा पराधं, विहितमविहितं वा सर्वमेतत् क्षमस्व। जय जय करुणाब्धे श्रीमहादेव शम्भो।